रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः एकादशः पाठः पुष्पोत्सवः उत्सवप्रियः भारतदेशः अत्र कुत्रचित् सस्योत्सवः भवति कुत्रचित् पशुत्सवः भवति कुत्रचित् धार्मिकोत्सवः भवति कुत्रचित् च ज्ञानोत्सवः एतेषु एव अस्ति अन्यतमः पुष्पोत्सवः इति अयं फूलवालों की सैर इति नामना प्रसिद्धः अस्ति देहल्याः मेहरौली क्षेत्रे अक्टूबर मासे अस्य आयोजनं भवति अस्मिन् अवसरे तत्र बहुविधानि पुष्पाणि दृश्यन्ते परं प्रमुखं आकर्षणं तु अस्ति पुष्पनिर्मितानि व्यजनानि जनाः एतानि पुष्पव्यजनानि योगमाया मन्दिरे भक्तियार काकी इत्यस्य समाधिस्थले च अर्पयन्ति केचन पाटलपुष्पैः निर्मितानि केचन कर्णिकाकारपुष्पैः अन्ये जपाकुसुमैः अपरे मल्लिकापुष्पैः इतरे च गेन्दापुष्पैः निर्मितानि व्यजनानि नयन्ति अयम् उत्सवः दिवसत्रयं यावत् प्रचलति एतेषु दिवसेषु पतङ्गानाम् उड्डयनं विविधाः क्रीडाः मल्लयुद्धं चापि प्रचलति विगतेभ्यः द्विशतवर्षेभ्यः पुष्पोत्सवः जनान् आनन्दयति मध्ये इयं परम्परा स्थगिता आसीत् परं स्वतन्त्रताप्राप्तेः पश्चात् इयं मनोहारिणी परम्परा पुनः समारब्धा पुष्पोत्सवः अद्यापि सोल्लासं सोत्साहं च प्रचलति शब्दार्थः उत्सवप्रियः उत्सवों का प्रेमी कुत्रचित् कहीं भी सस्योत्सवः फसलों का उत्सव पशुत्सवः पशुओं का उत्सव यानोत्सवः गाड़ियों का उत्सव अन्यतमः कई में से एक पुष्पोत्सवः फूलों का उत्सव इति नामना इस नाम से अवसरे अवसर पर पुष्प निर्मितानि फूलों से बने हुए व्यजनानि पंखे पुष्प व्यजनानि फूलों के पंखे समाधि स्थले दरगाह अर्पयन्ति अर्पित करते हैं पाटल पुष्पै गुलाब के पुष्पों से गुलाब के फूलों से कर्णिकार पुष्पै कनेर के फूलों से जपा पुष्पै जवा कुसुम के फूलों से गुड़हल के फूलों से मल्लिका पुष्पै चमेली के फूलों से नयन्ति ले जाते हैं यावत तक प्रचलति चलता है पतंगानाम पतंगों का उड्डयनम उड़ाना मल्लयुद्धम कुश्ती